श्री सरस्वती अष्टोत्तर सतनाम स्तोत्रम विनिपिस्तुन्नवारी बाल सुब्रमण्यम कलवला पल्ली सरस्वती महाभद्रा महामाया वरप्रदा श्री पद्मनिलया पद्माक्षी पद्मवक्त्रगा शिवानुजा पुस्तकभृत् ज्ञानमुद्रा रमा कामरूपा महाविद्या महापातकनाशिनी महाश्रिया मालिनी च महाभोगा महाभुज महाभागा महोत्साहा दिव्याङ्ग सुरवन्दिता महाकाली महापाश महाकारा महाङ्कुशा पीता च विमला विश्वा विद्युन्माला च वैष्णवी चिन्द्रिका चन्द्रवदना चन्द्रलेखा विभूषिता सावित्री सुरसा देवी दिव्यालङ्कारभूषिता देवी वसुधा तीव्रा महाभद्र महाबला भोगदा भारती भामा गोविंदा गोमती शिवा जटिला च विंध्याचल विंध्या विराजिता चंडिका वैष्णवी ब्राह्मी ब्रह्म ज्ञानसाधना सौदामिनी सुता मूर्तिः सुभद्रा सुरपूजिता सुवासिनी सुनासा च विनिद्रा पद्मलोचना विद्यारूपा विशालाक्षी ब्रह्मजाया महाफला त्रयी मूर्ति त्रिकालज्ञा त्रिगुणा शास्त्ररूपिणी शुंभासुर प्रमथिनी स्वरात्मिका रक्तबीज निहंत्री चामा चा अम्बिका तथा मुंडकाय प्रहरना धूम्रलोचन मदना सर्वे सौम्या सुरा सुरासुर नमस्कृता कालरात्रि कलाधारा रूपसौभाग्यदायिनी वाग्देवी च वरारोहा वाराही वारि चासना चित्राम्बरा चित्रगन्धा चित्रमाय विभूषिता कान्ता कामप्रदा वन्द्या विद्याधर सुपूजिता कान्ता कामप्रदा वन्द्या सुपूजिता श्वेतासना नीलभुजा चतुर्वर्गफलप्रदा चतुराननसाम्राज्य रक्तमध्या निरञ्जना हंसासना नील जंगा ब्रह्म विष्णु शिवात्मिका एवं सरस्वती देव्या नाम नाम अष्टोत्तरम सतम